परमात्मने नमः। ओम नमः भगवते वासुदेवाय। अथ श्रीमद्भगवद्गीता प्रथम अध्याय। अर्जुन विषाद धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं दूरं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यो महतीं जनुम् व्यूढां द्रुपदपुरेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुनः समायुधि युयुधान विराटस्य द्रुपदस्य महारथः। भीष्महेतुश्चिकितानः काशीराजस्य वीर्यवान् कुरुचिकुन्तिभोजस्य शैब्यस्य नरपुङ्गवः युधामन्युस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रद्रौपदेयाश्च सर्वैव महारथाः। अस्माकं तु विशिष्टाये तद्विदुर्भगिरत्तमा नायकामसैन्यस्य संघर्षं तां ब्रवीमि। भवान् भीष्मस्य कर्णस्य कीटस्य समितिञ्जयः अश्वत्थामाभिकर्णस्य सौमदत्तिञ्जयद्रथः अन्ये च बहवः शूरा मदर्थे व्यक्तजीविताः ज्ञानशस्त्रप्रहाराः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं तु इदमेतेषां बलं भीमाभिरक्षितम् अयोनेषु च सर्वेषु यथा भावमवस्थिताः विश्वमेवाभिरक्षन्तु भवन्तु सर्व एव हि। तस्य सञ्जयं हर्षं कुरु वृद्धा पितामहः सिंहनादं विनोदस्य
शङ्खं ततोह शङ्खस्य वीर्यस्य तमवानकपूर्णः सहस्रायेव अभ्यासन्तो सहस्रगुणराभवन् ततः सेतुर्युक्ते महती स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यं शङ्खं प्रदत्मतुः पञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पन्द्रं दत्तौ महाशङ्खं भीमकर्माधिकौदयः अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुरसमणिपुष्पकौ काश्यपः परमेश्वासः शिखण्डे च महारथः धृष्टद्युम्नो विराटश्च सत्यकीर्तिराजितः द्रुपदद्रौपदेयाश्च सर्वशक्तिपते सौभद्रश्च महाबाहो शङ्खं दद्मौ पृथक् पृथक् सहस्रैकराष्ट्राणां वीरायानि विदारय नभश्च पृथिवीं जय तुमुलाभिरनुनारय आथव्यावस्थितं दृष्ट्वा भर्तुरष्टं कपिभजः प्रोदिते शस्त्रसम्पाते बहुरुद्यम्य पाण्डवः तत्सर्वैः श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां श्रीकृष्णार्जुनसंवादे अर्जुनविषार्जुनो नाम प्रथमोऽध्यायः। अथ श्रीमद्भगवद्गीता द्वादशोऽध्यायः। भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता त्वां पर्युपासते ये चापि अक्षरम् अव्यक्तम् तेषां के योगवित्तमाः। श्रीभगवानुवाच मुनिरावेषु मनो ये मां युक्तो युक्ता उपासते श्रुत्वा परं वेदा ते युक्तमनागताः। ये तु अक्षरम् अविवेशाम् अव्यक्तं पर्युपासते सर्वत्रम् अचिन्त्यं च दूरस्थम् अचलं ध्रुवम्
Yeah.